श्रीगोमात्रे नमः। अद्य वासरः पंचाङ्गम् आङ्ग्लेयसंवत्सरप्रकारेण मे मासे बुधवासरे षष्ठीदिनाङ्कः 2026तमे वर्षे सनातनपञ्चाङ्गप्रकारेण श्रीपराभवनामसंवत्सरे उत्तरायणे वसन्तऋतु वैशाखमासे कृष्णपक्षे सौम्यवासरे पञ्चम्यां तिथौ मूलानक्षत्रे अद्य कुमारः नामस्मरणमुत्तमम्। तस्य देवस्य प्रीत्यर्थम् अहम् एकं श्लोकं पठामि। कार्तिकेया करुणामृतपूर्णदृष्ट्या कामादिरोगकलुषीकृतदुष्टचित्तं भक्त्या तु ममावकलाधरकान्तिकान्त्या वल्लीशनाथ मम देहि करावलम्बम्। सर्वेषामपि विनायक सोदरस्यानुग्रहप्राप्तिरस्तु। शुभमस्तु। तदास्तु। श्रीरस्तु। जय गो माता।